आत्मा इति आत्मपक्षम् अद्वैतमतं निरूपयति। तत्र प्रथमतया आब्रह्मस्तम्भपर्यन्तं देश अनवच्छिन्नमात्मा इति निरूपयित्वा तदनु भूतवर्तमानभाविन्यनवच्छिन्नमात्मा इति कालानवच्छिन्नमात्मा इत्यपि निरूपणमपि कृत्वा अनन्तरं वस्त्वनवच्छिन्नम् आत्मा इति परिदृश्यमानं त्रयन्नपानादिविशिष्टं मिथ्या इति अनात्मानं मिथ्यात्वं निराकरोति, तद्वारा अद्वैतमतं स्थापयति। अत्र वस्त्वनवच्छिन्नम् आत्मा इत्यत्र भिन्नं हि वस्तु वस्त्वन्तरस्य अन्तो भवति इति। अत्र भिन्नं नाम न त्रुटीकरणं भग्नात्मानम् इति न स्वीकरणीयः। अत्र किमित्युक्ते एतद् वस्तु अपेक्षया एतद्वस्तु भिन्नं भवति, एतद्वस्तु अपेक्षया एतद्वस्तु भिन्नं भवति। आङ्ग्लभाषायां डिफरेंट इति वदन्ति। ओके, सेकेंड वन, फर्स्ट वन, सेकेंड वन इत्यत्र एकस्य वस्तुनः दर्शनान्ते वस्त्वन्तरस्य आरम्भो भवति। किम्? एकस्य वस्तुनः दर्शनान्ते वस्त्वन्तरस्य आरम्भो भवति इतिवत् तत्र अन्नमय प्राणमय मनोमय विज्ञानमय आनंदमय आत्मविषयान् अनुभूय अनन्तरं ब्रह्मसत्यं जगन्मिथ्या आनन्दैक अनुभूतिः यत्र संजायते तदेव मोक्षः इति अद्वैतमतं तत्र निरूपयन्ति शङ्करभगवत्पादाः। अत्र यच्चाप्नोति यदा दत्ते यच्चात्ति विषयानिह यच्चास सन्ततिर्भावः तस्मादात्मेति कीर्त्यते इति आत्मलक्षणमपि तत्र प्रतिबोधितं भवति। अनेन देशकालवस्त्वनवच्छिन्नमात्मा इति अद्वैतमतं निरूपयन्ति शङ्करभगवत्पादाः। राम राम।